लभन्देहपुत्रान् लभन्देहपुत्रान् सर्वस्यार्थे सर्वस्य चित्ते सर्वमेव तेनाप्नोति सर्वं जयते वृद्ध्यास्महं येन्नमसोपसद्य मित्रं देवं मित्रधेयं नोऽस्तु मनोराधानि हविषा वर्धयन्तः सतङ्गीरेव शरदः सवीराः नवो नवो भवति गायमानान्नां केतुर्दशमेत्यग्रे भागं देवेभ्यो विदधात्यायं प्रचन्द्रमाश्चिरति दीर्घमायुः सुमङ्गले नियं वसो निमागुं समेत पश्यता सौभाग्यमस्ये तत्त्वायादास्थं विपरेतना इमां त्वमिन्द्रमेध्वस्य पुत्रागुं शुभगाङ्गुरो दशास्यां पुत्रानादेहि पदिमेकादशं कृते शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रियेन्द्रियतिष्ठते सरस्वती सरस्वती सविता पश्चादाः